अथ तृतीयोऽध्यायः। सूत उवाच। जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलम् आदौ लोकसिसृक्षया यस्याम्भसि शयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजादासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् पश्यन्त्यदो रूपम् अधभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनासिकम् सहस्रमौल्यम्बरकुण्डलोल्लसत् एतन्नानावताराणाम् निधानम् बीजमव्ययम् यस्यांशांशेन सृज्यन्ते देवतिर्यङ् नरादयः स एव प्रथमम् देवः कौमारम् सर्गमास्थितः चचार दुश्चरम् ब्रह्म ब्रह्मचर्यम् अखण्डितम् द्वितीयम् तु भवायास्य रसातलगताम् महीम् उद्धरिष्यन् उपादत्त यज्ञेशः सौकरम् वपुः तृतीयम् ऋषिसर्गम् च देवर्षित्वम् उपेत्य सः तन्त्रम् सात्वतमाचष्ट नैष्कर्म्यम् कर्मणाम् यतः तुर्ये धर्मकलासर्गे नरनारायणावृषि भूत्वात्मोपशमोपेतम् अकरोद्दुश्चरम् तपः पञ्चमहाकपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यम् तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वम् वृतः प्राप्तो न सूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकूत्याम् रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैः अपात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्याम् तु नाभेर्जात उरुक्रमः दर्शयन् वर्त्मधीराणाम् सर्वाश्रमनमस्कृतम् ऋषिभिर्याचितो भेजे नवमम् पार्थिवम् वपुः दुग्धे माम् ओषधीर्विप्राः तेनायम् स उषत्तमः रूपम् स जगृहे मात्स्यम् चाक्षुषोधि सम्प्लवे नाव्यारोप्य महीमय्याम् अपाद्वैवस्वतम् मनुम् सुरासुराणाम् उदधिम् मत्नताम् मन्दराचलम् दध्रे कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरम् द्वादशमम् त्रयोदशममेव च अपाययत् सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशम् नारसिंहम् बिभ्रद्दैत्येन्द्रमूर्जितम् ददारकरजैर्वक्षसि एरकाम् कटकृद्यता पञ्चदशम् वामनकम् कृत्वागाद् बलेः पदत्रयम् याचमानः प्रत्यादित्सुः त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्त कृत्वः कुपितो निःक्षत्राम् अकरोन्महीम् ततः सप्तदशे जातः सत्यवत्याम् पराशरात् चक्रे वेदतरोः दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशति मे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् अहरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अतासौ युगसन्ध्यायाम् दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्केर्जगत्पतिः। अवतारा हि असङ्ख्येया हरेः सत्त्वनिधेर्द्विजाः। यथा विदासिनः कुल्याः सरसस्युः सहस्रशः। ऋषयो मनवो देवा मनुपुत्र महौजसः। कलाः सर्वे हरेरेव सप्रजापतयस्तथा। एते चांशकलाः पुंसः कृष्णस्तु भगवान् स्वयम्। इन्द्रारिव्याकुलम् लोकम् मृडयन्ति युगे युगे। जन्मगुह्यम् भगवतो य एतत्प्रयतो नरः। सायम् प्रातर्गृणन् भक्त्या दुःखग्रामाद्विमुच्यते। एतद्रूपम् भगवतो ह्यरूपस्य चिदात्मनः। मायागुणैः विरचितम् महदादिभिरात्मनि। यथा नभसि मेघौघो रेणुर्वा पार्थिवोऽनिले। एवम् द्रष्टरि दृश्यत्वम् आरोपितम् अबुद्धिभिः। अतः परम् यदव्यक्तम् अव्यूढगुणव्यूहितम् अदृष्टाश्रुतवस्तुत्वात् स जीवो यत्पुनर्भवः। यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा। अविद्यया आत्मनि कृते इति तद्ब्रह्मदर्शनम्। यद्येषोपरता देवी माया वैशारदीमतिः। सम्पन्न एवेति विदुः महिम्नि स्वे महीयते। एवम् जन्मानि कर्माणि ह्यकर्तुः अजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः। स वा इदम् विश्वम् अमोघलीलः सृजत्यवत्यत्ति न सज्जतेऽस्मिन्। भूतेषु चान्तर्हित आत्मतन्त्रः षाड्वर्गिकम् जिघ्रति षड्गुणेशः। न चास्य कश्चित् निपुणेन धातुः अवैति जन्तुः कुमनीशमूतिः। नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाज्ञः। स वेदधातुः पदवीम् परस्य दुरन्तवीर्यस्य रथाङ्कपाणेः। यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम्। अतेह धन्या भगवन्त इत्थम् यद्वासुदेवे अखिललोकनाथे। कुर्वन्ति सर्वात्मकम् आत्मभावम् न यत्र भूयः परिवर्त उग्रः। इदम् भागवतम् नाम पुराणम् ब्रह्मसंमितम्। इदम् भागवतम् नाम पुराणम् ब्रह्मसंमितम्। उत्तमश्लोकचरितम् चकार भगवान् ऋषिः। निःश्रेयसाय लोकस्य धन्यम् स्वस्त्ययनम् महत्। तदिदम् ग्राहयामास सुतम् आत्मवताम् वरम्। सर्ववेदेतिहासानाम् सारम् सारम् समुद्धृतम् स तु संश्रावयामास महाराजम् परीक्षितम्। प्रायोपविष्टम् गङ्गायाम् परीतम् परमर्षिभिः। कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह। कलौ नष्टदृशाम् एष पुराणार्कोऽधुनोदितः। तत्र कीर्तयतो विप्राः विप्रर्षेर्भूरि तेजसः। अहम् चाद्यगमम् तत्र निविष्टः तदनुग्रहात्। सोऽहं वः श्रावयिष्यामि यथाधीतम् यथामति। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।